हरिः ओम् अथ नारायण सूक्तम्। हरिः ओम् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमा नित्यं विश्वं नारायणगं हरिं विश्वमे वेदं पुरुषश्चद विश्वमुपजीवति पतिं विश्वास्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परा नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्यं नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्ते विश्वं शम्भुवं पद्मकोशप्रतीकासगुं हृदयं चाप्यधोमुखम् अद्यो निष्ठया वितस्यान्ते नाम्भ्यामुपरि तिष्ठति ज्वालमालाकुलाभान्ति विश्वास्यातनं महत् सन्ततगुं शिलाभिस्तु लम्बात्याकोशसन्निभं तस्यान्ते शिरसिगुं सूक्ष्मं तस्मिन् सर्वं सुप्रतिष्ठितं तस्य मध्ये महाग्नग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभुग्भजनं तिष्ठान्नाहारमजरः कविः तिर्यगूर्ध्वमदाशायी रस्यमस्तस्यन् सन्तता सन्तापयति स्वं देह मां पादतलमस्तकः तस्य मध्ये वह्निशिखा अणिर्योर्ध्वा व्यवस्थितः नीलतो यद मध्यस्था विद्युल्लेखे भास्वर नीवारशोकवत्तन्वी पीता भास्वत्यरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवा स हरिषेन्द्रः परमाश्वर ऋतुगं सत्यं परं ब्रह्मं पुरुषकृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। हरिः ओम् अथ नारायण सूक्तम्। हरिः ओम् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमा नित्यं विश्वं नारायणगं हरिं विश्वमे वेदं पुरुषश्चद विश्वमुपजीवति पतिं विश्वास्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परा नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्यं नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्ते विश्वं शम्भुवं पद्मकोशप्रतीकासगुं हृदयं चाप्यधोमुखम् अद्यो निष्ठया वितस्यान्ते नाम्भ्यामुपरि तिष्ठति ज्वालमालाकुलाभान्ति विश्वास्यातनं महत् सन्ततगुं शिलाभिस्तु लम्बात्याकोशसन्निभं तस्यान्ते शिरसिगुं सूक्ष्मं तस्मिन् सर्वं सुप्रतिष्ठितं तस्य मध्ये महाग्नग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभुग्भजनं तिष्ठान्नाहारमजरः कविः तिर्यगूर्ध्वमदाशायी रस्यमस्तस्यन् सन्तता सन्तापयति स्वं देह मां पादतलमस्तकः तस्य मध्ये
मध्ये वह्निशिखा अनिर्योर्ध्वा व्यवस्थितः नीलतो यद मध्यस्थ विद्युल्लेखे भास्वर नीवारशोकवत्तन्वी पीता भास्वत्यरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवा स हरिषेन्द्रः परमेश्वर ऋतुग्वं सत्यं परं ब्रह्मं पुरुषकृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हरिः ओम् अथ नारायण सूक्तम् हरिः ओम् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमा नित्यं विश्वं नारायणगं हरिं विश्वमे वेदं पुरुषश्चद विश्वमुपजीवति पतिं विश्वास्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परा नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्तं नारायण स्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्ते विश्वं शम्भुवं पद्मकोश प्रतीकास गुं हृदयं चाप्यधोमुखम् अद्यो निष्ठया वितस्यान्ते नाम्भ्यामुपरि तिष्ठति ज्वालमालाकुलाभ्भान्ति विश्वास्यातनं महत् सन्ततगुं शिलाभिस्तु लम्बात्याकोशसन्निभं तस्यान्ते शिरसिगुं सूक्ष्मं तस्मिन् सर्वं सुप्रतिष्ठितं तस्य मध्ये महाग्नग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्भजनं तिष्ठान्नाहारमजरः कविः तिर्यगूर्ध्वमदाशायी रस्यमस्तस्यन् सन्तता सन्तापयति स्वं देह मां पादतलमस्तकः तस्य मध्ये वह्निशिखा अनिर्योर्ध्वा व्यवस्थितः नीलतो यद मध्यस्थ विद्युल्लेखे भास्वर नीवारशोकवत्तन्वी पीता भास्वत्यरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवा स हरिषेन्द्रः परमेश्वर ऋतुग्वं सत्यं परं ब्रह्मं पुरुषकृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हरिः ओम् अथ नारायण सूक्तम् हरिः ओम् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमा नित्यं विश्वं नारायणगं हरिं विश्वमे वेदं पुरुषश्चद विश्वमुपजीवति पतिं विश्वास्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परा नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्तं नारायण स्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्ते विश्वं शम्भुवं पद्मकोश प्रतीकास गुं हृदयं चाप्यधोमुखम् अद्यो निष्ठया वितस्यान्ते नाम्भ्यामुपरि तिष्ठति ज्वालमालाकुलाभ्भान्ति विश्वास्यातनं महत् सन्ततगुं शिलाभिस्तु लम्बात्
लम्बत्याकोशसन्निभम् तस्यान्ते शिरसि गुं सूक्ष्मं तस्मिन् सर्वं सुप्रतिष्ठितम् तस्य मध्ये महाग्नग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्भजनं तिष्ठान्नाहारमजरः कविः तिर्यग्गूर्ध्वमदाशायी रस्यमस्तस्यन् सन्तता सन्तापयति स्वं देह मां पादतलमस्तकः तस्य मध्ये वह्निशिखा अणिर्योर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे बभास्वर नीवारशोकवत्तन्वी पीता भास्वत्यरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवा स हरिषेन्द्रः परमाश्वर ऋतुग्वं सत्यं परं ब्रह्मं पुरुषकृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हरिः ओम् अथ नारायण सूक्तम् हरिः ओम् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवम् अक्षरं परमं पदम् विश्वतः परमा नित्यं विश्वं नारायणगं हरिम् विश्वमे वेदं पुरुषश्चद विश्वमुपजीवति पतिं विश्वास्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परा नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्यं नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्ते विश्वं शम्भुवं पद्मकोश प्रतीकास गुं हृदयं चाप्यधोमुखम् अद्यो निष्ठया वितस्यान्ते नाम्भ्यामुपरि तिष्ठति ज्वालमालाकुलाभान्ति विश्वास्यातनं महत् सन्ततगुं शिलाभिस्तु लम्बत्याकोशसन्निभम् तस्यान्ते शिरसि गुं सूक्ष्मं तस्मिन् सर्वं सुप्रतिष्ठितम् तस्य मध्ये महाग्नग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्भजनं तिष्ठान्नाहारमजरः कविः तिर्यग्गूर्ध्वमदाशायी रस्यमस्तस्यन् सन्तता सन्तापयति स्वं देह मां पादतलमस्तकः तस्य मध्ये वह्निशिखा अणिर्योर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे बभास्वर नीवारशोकवत्तन्वी पीता भास्वत्यरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवा स हरिषेन्द्रः परमाश्वर ऋतुग्वं सत्यं परं ब्रह्मं पुरुषकृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हरिः ओम् अथ नारायण सूक्तम् हरिः ओम् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवम् अक्षरं परमं पदम् विश्वतः परमा नित्यं विश्वं नारायणगं हरिम् विश्वमे वेदं पुरुषश्चद विश्वमुपजीवति पतिं विश्वास्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परा नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्यं नारायणस्थितः अनन्तमव्ययं कविगुं
समुद्रेऽन्ते विश्वं शम्भुवम् पद्मकोश प्रतीकास गुं हृदयं चाप्यधोमुखम् अद्यो निष्ठया वितस्यान्ते नाम्भ्यामुपरि तिष्ठति ज्वालमालाकुलाभान्ति विश्वास्यातनं महत् सन्ततगुं शिलाभिस्तु लम्बात्याकोशसन्निभम् तस्यान्ते शिरसि गुं सूक्ष्मं तस्मिन् सर्वं सुप्रतिष्ठितम् तस्य मध्ये महाग्नग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभुग्भजनं तिष्ठान्नाहारमजरः कविः तिर्यग्गूर्ध्वमदाशायी रस्यमस्तस्यन् सन्तता सन्तापयति स्वं देह मां पादतलमस्तकः तस्य मध्ये वह्निशिखा अणिर्योर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे भास्वर नीवारशोकवत्तन्वी पीता भास्वत्यरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवा स हरिषेन्द्रः परमाश्वर ऋतुग्वं सत्यं परं ब्रह्मं पुरुषकृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हरिः ओम् अथ नारायण सूक्तम् हरिः ओम् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवम् अक्षरं परमं पदम् विश्वतः परमा नित्यं विश्वं नारायणगं हरिम् विश्वमे वेदं पुरुषश्चद विश्वमुपजीवति पतिं विश्वास्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परा नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्तं नारायणः स्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्ते विश्वं शम्भुवम् पद्मकोश प्रतीकास गुं हृदयं चाप्यधोमुखम् अद्यो निष्ठया वितस्यान्ते नाम्भ्यामुपरि तिष्ठति ज्वालमालाकुलाभान्ति विश्वास्यातनं महत् सन्ततगुं शिलाभिस्तु लम्बात्याकोशसन्निभम् तस्यान्ते शिरसि गुं सूक्ष्मं तस्मिन् सर्वं सुप्रतिष्ठितम् तस्य मध्ये महाग्नग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभुग्भजनं तिष्ठान्नाहारमजरः कविः तिर्यग्गूर्ध्वमदाशायी रस्यमस्तस्यन् सन्तता सन्तापयति स्वं देह मां पादतलमस्तकः तस्य मध्ये वह्निशिखा अणिर्योर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे भास्वर नीवारशोकवत्तन्वी पीता भास्वत्यरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवा स हरिषेन्द्रः परमाश्वर ऋतुग्वं सत्यं परं ब्रह्मं पुरुषकृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हरिः ओम् अथ नारायण सूक्तम् हरिः ओम् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवम् अक्षरं परमं पदम् विश्वतः परमा नित्यं विश्वं नारायणगं हरिम् विश्वमे वेदं पुरुषश्चद विश्वमुपजीवति पतिं विश्वास्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्व
विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परा नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्यं नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्ते विश्वं शम्भुवं पद्मकोश प्रतीकास गुं हृदयं चाप्यधोमुखम् अद्यो निष्ठया वितस्यान्ते नाम्भ्यामुपरि तिष्ठति ज्वालमालाकुलाभान्ति विश्वास्यातनं महत् सन्ततगुं शिलाभिस्तु लम्बात्याकोशसन्निभम् तस्यान्ते शिरसि गुं सूक्ष्मं तस्मिन् सर्वं सुप्रतिष्ठितम् तस्य मध्ये महाग्नग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्भजनं तिष्ठान्नाहारमजरः कविः तिर्यग्गूर्ध्वमदाशायी रस्यमस्तस्यन् सन्तता सन्तापयति स्वं देह मां पादतलमस्तकः तस्य मध्ये वह्निशिखा अणिर्योर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे भास्वर नीवारशोकवत्तन्वी पीता भास्वत्यरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवा स हरिषेन्द्रः परमाश्वर ऋतुगं सत्यं परं ब्रह्मं पुरुषकृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हरिः ओम् अथ नारायण सूक्तम् हरिः ओम् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमा नित्यं विश्वं नारायणगं हरिम् विश्वमे वेदं पुरुषश्चद विश्वमुपजीवति पतिं विश्वास्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परा नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्यं नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्ते विश्वं शम्भुवं पद्मकोश प्रतीकास गुं हृदयं चाप्यधोमुखम् अद्यो निष्ठया वितस्यान्ते नाम्भ्यामुपरि तिष्ठति ज्वालमालाकुलाभान्ति विश्वास्यातनं महत् सन्ततगुं शिलाभिस्तु लम्बात्याकोशसन्निभम् तस्यान्ते शिरसि गुं सूक्ष्मं तस्मिन् सर्वं सुप्रतिष्ठितम् तस्य मध्ये महाग्नग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्भजनं तिष्ठान्नाहारमजरः कविः तिर्यग्गूर्ध्वमदाशायी रस्यमस्तस्यन् सन्तता सन्तापयति स्वं देह मां पादतलमस्तकः तस्य मध्ये वह्निशिखा अणिर्योर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे भास्वर नीवारशोकवत्तन्वी पीता भास्वत्यरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवा स हरिषेन्द्रः परमाश्वर ऋतुगं सत्यं परं ब्रह्मं पुरुषकृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हरिः ओम् अथ नारायण सूक्तम् हरिः ओम्
सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवम् अक्षरं परमं पदम् विश्वतः परमा नित्यं विश्वं नारायणगं हरिम् विश्वमे वेदं पुरुषश्चद विश्वमुपजीवति पतिं विश्वास्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परा नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्यं नारायणः स्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्ते विश्वं शम्भुवं पद्मकोश प्रतीकास गुं हृदयं चाप्यधोमुखम् अद्यो निष्ठया वितस्यान्ते नाम्भ्यामुपरि तिष्ठति ज्वालमालाकुलाभान्ति विश्वास्यातनं महत् सन्ततगुं शिलाभिस्तु लम्बात्याकोशसन्निभम् तस्यान्ते शिरसिगुं सूक्ष्मं तस्मिन् सर्वं सुप्रतिष्ठितम् तस्य मध्ये महाग्नग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्भजनं तिष्ठान्नाहारमजरः कविः तिर्यगूर्ध्वमदाशायी रस्यमस्तस्य सन्तता सन्तापयति स्वं देह मां पादतलमस्तकः तस्य मध्ये वह्निशिखा अणिर्योर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे बभास्वर नीवारशोकवत्तन्वी पीता भास्वत्यरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवा स हरिषेन्द्रः परमाश्वर ऋतुग्वं सत्यं परं ब्रह्मं पुरुषकृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हरिः ओम् अथ नारायण सूक्तम् हरिः ओम् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवम् अक्षरं परमं पदम् विश्वतः परमा नित्यं विश्वं नारायणगं हरिम् विश्वमे वेदं पुरुषश्चद विश्वमुपजीवति पतिं विश्वास्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परा नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्यं नारायणः स्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्ते विश्वं शम्भुवं पद्मकोश प्रतीकास गुं हृदयं चाप्यधोमुखम् अद्यो निष्ठया वितस्यान्ते नाम्भ्यामुपरि तिष्ठति ज्वालमालाकुलाभान्ति विश्वास्यातनं महत् सन्ततगुं शिलाभिस्तु लम्बात्याकोशसन्निभम् तस्यान्ते शिरसिगुं सूक्ष्मं तस्मिन् सर्वं सुप्रतिष्ठितम् तस्य मध्ये महाग्नग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्भजनं तिष्ठान्नाहारमजरः कविः तिर्यगूर्ध्वमदाशायी रस्यमस्तस्य सन्तता सन्तापयति स्वं देह मां पादतलमस्तकः तस्य मध्ये वह्निशिखा अणिर्योर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे बभास्वर नीवारशोकवत्त
वत्तन्वी पीता भास्वत्यरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवा स हरिषेन्द्रः परमेश्वर ऋतुग्वं सत्यं परं ब्रह्मं पुरुषकृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हरिः ओम् अथ नारायण सूक्तम् हरिः ओम् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवम् अक्षरं परमं पदम् विश्वतः परमा नित्यं विश्वं नारायणगं हरिम् विश्वमे वेदं पुरुषश्चद विश्वमुपजीवति पतिं विश्वास्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परा नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्यं नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्ते विश्वं शम्भुवं पद्मकोश प्रतीकास गुं हृदयं चाप्यधोमुखम् अद्यो निष्ठया वितस्यान्ते नाम्भ्यामुपरि तिष्ठति ज्वालमालाकुलाभान्ति विश्वास्यातनं महत् सन्ततगुं शिलाभिस्तु लम्बात्याकोशसन्निभं तस्यान्ते शिरसिगुं सूक्ष्मं तस्मिन् सर्वं सुप्रतिष्ठितं तस्य मध्ये महाग्नग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभुग्भजनं तिष्ठान्नाहारमजरः कविः तिर्यगूर्ध्वमदाशायी रस्यमस्तस्यन् सन्तता सन्तापयति स्वं देह मां पादतलमस्तकः तस्य मध्ये वह्निशिखा अणिर्योर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे भास्वर नीवारशोकवत्तन्वी पीता भास्वत्यरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवा स हरिषेन्द्रः परमेश्वर ऋतुग्वं सत्यं परं ब्रह्मं पुरुषकृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हरिः ओम् अथ नारायण सूक्तम् हरिः ओम् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवम् अक्षरं परमं पदम् विश्वतः परमा नित्यं विश्वं नारायणगं हरिम् विश्वमे वेदं पुरुषश्चद विश्वमुपजीवति पतिं विश्वास्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परा नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्यं नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्ते विश्वं शम्भुवं पद्मकोश प्रतीकास गुं हृदयं चाप्यधोमुखम् अद्यो निष्ठया वितस्यान्ते नाम्भ्यामुपरि तिष्ठति ज्वालमालाकुलाभान्ति विश्वास्यातनं महत् सन्ततगुं शिलाभिस्तु लम्बात्याकोशसन्निभं तस्यान्ते शिरसिगुं सूक्ष्मं तस्मिन् सर्वं सुप्रतिष्ठितं तस्य मध्ये
महाग्नग्निर्विश्वार्चिर्विश्वतो मुखः सोग्र भुग्भजनं तिष्ठान्नाहारमजरः कविः तिर्यग्गूर्ध्वमदाशायी रस्यमस्तस्यन् सन्तत सन्तापयति स्वं देह मां पादतलमस्तकः तस्य मध्ये वह्निशिखा अणिर्योर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे बभास्वर नीवारशोकवत्तन्वी पीता भास्वत्यरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवा स हरिषेन्द्रः परमाश्वर ऋतुग्वं सत्यं परं ब्रह्मं पुरुष कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्।